मनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दर्पा दुद्धरो दर्पराजिता इतमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्तिः शताननः एकोनेकत्तवक्तित्युत्पादमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गो चन्दनाङ्गदिः वीरः रक्षणः शून्याघृतासीरचलश्चला अमानीमानदो मान्यो लोकस्वामी त्रिलोकदुत् सुमेधा मेधजोदन्या सच्चमेजोदरादरा तेजो दृशि धृतिधरा प्रकाशात्मा प्रतापनः ऐकात्मो गयाग्रजः चतुरात्मो चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरार्बाहु चतुर्वेदविवेकपात् समावर्ती निवृतात्मा दुर्जयो दूरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा